गणाना गणपतिम गणपतिगुं हवामहे गणपतिमिति गणपतिम हवामहे कविम कविं कवीनां कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन् शृण्वन्नूतिभिः ऊतिभिः सीद ऊतिभिरित्यूतिभिः सीदसादनम् सादनमिति सादनम् नमस्ते ते रुद्र रुद्रमन्यवे मन्यव उतो उतो ते उतो इत्युतो त इषवे इषवे नमः नम इति नमः नमस्ते ते अस्तु अस्तु धन्वने धन्वने बाहुभ्याम् बाहुभ्यामुत बाहुभ्यामिति बाहुभ्याम् उत ते ते नमः नम इति नमः याते त इषुः इषुः शिवतमा शिवतमा शिवम् शिवतमेति शिवतमा शिवम् बभूव बभूवते ते धनुः धनुरिति धनुः शिवा शरव्या शरव्याय या तव तव तया तया नः नो रुद्र रुद्रमृडया मृडयेति मृडया या ते ते रुद्र रुद्र शिवा शिवा तनूः तनूरघोरा अघोर पापकाशिनी अपापकाशिनीत्यपाप काशिनी तया नः नस्तनुवा तनुवा शन्तमया शन्तमया गिरिशन्त शन्तमयेति शं तमया गिरिशन्ताभि गिरिशन्तेति गिरिशन्त अभिचाकशीः चाकशीहीति चाकशीः यामिषुम् इषुम् गिरिशन्त गिरिशन्तहस्ते गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि बिभर्ष्यस्तवे अस्तव इत्यस्तवे शिवाङ्गिरित्र गिरित्रताम् गिरित्रेति गिरित्र तां कुरु कुरु मा हिगुंसीः हिगुंसीः पुरुषम् पुरुषम् जगत् जगदिति जगत् शिवेन वचसा वचसा त्वा त्वा गिरिश गिरिशाच्छ अच्छा वदामसि वदामसीति वदामसि यथा नः नः सर्वम् सर्वमित् इज्जगत् जगदयक्ष्मम् अयक्ष्मगुं सुमनाः सुमना असत् सुमना इति सुमनाः असदित्यसत् अध्यवोचत् अवोचदधिवक्ता अधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो दैव्यः दैव्यो भिषक् भिषगिति भिषक् अहीगुश्च च सर्वान् सर्वाञ्जम्भयन्
जम्भजन् सर्वाः सर्वाश्च च यातु धान्यः यातु धान्य इति यातु धान्यः असौ यः यस्ताम्रः ताम्रो अरुणः अरुण उत उत बभ्रुः बभ्रुः सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च चेमाम् इमागुम् रुद्राः रुद्रा अभितः अभितो दिक्षु दिक्षुश्रिताः श्रिताः सहस्रशः सहस्रशो वा सहस्रश इति सहस्रशः अवैषाम् एषा गुम्हेडः हेड ईमहे ईमह इति महे असौ यः योऽवसर्पति अवसर्पति नीलग्रीवः अवसर्पतीत्यवसर्पति नीलग्रीवो विलोहितः नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उतैनम् एनम् गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन्नदृशन् अदृशन्नुदहार्यः उदहार्य इत्युदहार्यः उतैनम् एनम् विश्वा विश्वाभूतानि भूतानि सः स दृष्टः दृष्टो मृडयाति मृडयाति नः न इति नः नमो अस्तु अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीडुषे सहस्राक्षायेति सहस्र अक्षाय मीढुष इति मीढुषे अथो ये अथो इत्यथो ये अस्य अस्य सत्त्वानः सत्त्वानोऽहम् अहम् तेभ्यः तेभ्योऽकरम् अकरन्नमः नम इति नमः प्रमुञ्च मुञ्च धन्वनः धन्वनस्त्वम् त्वमुभयोः उभयोरार्त्नियोः आर्त्नियोर्ज्याम् ज्यामिति ज्याम् याश्च च ते ते हस्ते हस्त इषवः इषवः परा पराताः ता भगवः भगवो वप भगव इति भगवः वपेति वप अवतत्य धनुः अवतत्येत्यव तत्य धनुस्त्वम् त्वगुम् सहस्राक्ष सहस्राक्षसतेषु धे सहस्राक्षेति सहस्र अक्ष सतेषु ध इति शत इषु धे निशीर्यशल्यानाम् निशीर्येति निशीर्य शल्यानाम् मुखा मुखा शिवः शिवो नः नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव विज्यम् धनुः विज्यमिति विज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवागुम् उत बाणवानिति बाणवान् उतेत्युत अनेशन्नस्य अस्येषवः इषव आभुः आभुरस्य अस्य निषङ्गतिः निषङ्गतिरिति निषङ्गतिः याते ते हेतिः हेतिर्मेढुष्टम
मेढुष्टमहस्ते मेढुष्टमेति मेढुः तमा हस्ते बभूव बभूवते ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वतः विश्वतस्त्वम् त्वमयक्ष्मया अयक्ष्मया परि परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधाय नातताय अनातताय धृष्णवे अनाततायेत्यनातताय धृष्णवरिति धृष्णवे उभाभ्यामुत उतते ते नमः नमो बाहुभ्याम् बाहुभ्यान्तव बाहुभ्यामिति बाहुभ्याम् तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् वृणक्तु वृणक्तु विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरितिषु धिः तवारे आरे अस्मत् अस्मन्नि निधेहि धेहि तम् तमिति तम् ॐ